गोविन्दं भज गोविन्दं भज गोविन्दं भज गोविन्दं गोविन्दं भज मूढमते गोविन्दं भज मूढमते. Verse number 27 onwards, Bhaja Govindam text we will learn today. Repeat after me. Geyam गेयं Gita गीता गीता Nama नाम Sahasram सहस्रं Geyam गेयं Sripati श्रीपति Rupam रूपं Ajasram अजस्रं Neyam नेयं Sajjana सज्जन Sange संगे Chittam चित्तं Deyam देयं Deenajanaya दीनजनाय Cha Vittam. च वित्तं। Let us see the translation. Regularly recite from Bhagavad Gita. Meditate on Vishnu, Shripati in your heart and chant his 1,000 glories name, Vishnu Sahasranam. Take delight to be with the noble and the holy. Distribute your wealth in charity to the poor and the needy. Stanza is composed by Sumatin Acharya of Adi Shankaracharya. Geyam Gita Nama Sahasram गेयं गीता नाम सहस्रं Dheyam Shripati Rupam Ajasram श्रीपति रूपम अजस्रम Neyam Sajjana Sange Chittam नेयं सज्जन संगे चित्तं चित्तम Deyam Deena Janaya Cha Vittam देयं दीनजनाय च दीनजनाय वित्तं Deyam Deena Janaya Cha Vittam दीनजनाय च वित्तं। दो लाइन गेयम गीता नाम सहस्रम धेयम श्रीपति रूपम अजस्रम गेयं गीता नाम सहस्रम ध्येयं श्रीपति रूपम अजस्रम नेयम सज्जन संगे चित्तम देयम दीन जनाय च वित्तम नेयं सज्जन संगे दीनजनाय चित्तं। पूरा श्लोक गेयम गीता गीता नाम सहस्रम देयम श्रीपति रूपम अजस्रम नेयम सज्जन संगे चित्तम देयम दीन जनाय च वित्तम गेयं गीता नाम सहस्रम ध्येयं श्रीपति रूपम अजस्रम संगे ध्येयं दीनजनाय च वित्तम। ट्यून में सीखेंगे गेयम गीता नाम सहस्रम सहस्रम गेयं गीता नाम गेयम गीता नाम सहस्रम गेयं गीता नाम सहस्रम् देयं श्रीपति रूपमजस्रम देयं श्रीपति रूपमजस्रम् देयं श्रीपति रूपमजस्रम देयं श्रीपति रूपमजस्रम्
नेयं सज्जन संगे चेतं नेयं सज्जनसङ्गे सज्जनसङ्गेतं नेयं सज्जन संगे चेतं नेयं सज्जनसङ्गेतं देयं दीनजनाय च वेत्तं देयं दीनजनाय देयं दीनजनाय च वेत्तं देयं दीनजनाय च वित्तं दोनों लाइन एक साथ गेयं गीता नाम सहस्रम देयं श्रीपतिरूपमजस्रम् गेयं गीतानामहस्रं देयं श्रीपतिरूपमजस्रम् गेयं गीता नाम सहस्रम देयं श्रीपतिरूपमजस्रम् गेयं गीतानामहस्रं देयं नेयं सज्जन संगे चेतं देयं दीनजनाय च वेत्तं देयं दीनजनाय च वित्तं नेयं सज्जन संगे चेतं देयं दीनजनाय च वेत्तं नेयं सज्जनसङ्गेतं देयं दीनजनाय च वित्तं पूरा श्लोक गेयं गीता नाम सहस्रम देयं श्रीपतिरूपमजस्रम् देयं सज्जन संगे चेतं देयं दीनजनाय च वित्तं नेयं गीतानामहस्रं श्रीपतिरूपमजस्रं देयं देयं दीनजनाय च वित्तं one more time गेयं गीता नाम सहस्रम देयं श्रीपतिरूपमजस्रम् नेयं सज्जन संगे चेतं देयं दीनजनाय च वेत्तं गेयं देयं भज गोविन्दं भज गोविन्दं भज गोविन्दं भज मूढमते वर्स नंबर 28 सुखतः प्रियते रामाभोगः पश्चादन्त शरीरे रोगः यद्यपि लोके मरणं शरणं तदपि न मुञ्चति पापा चरणं
Very readily one indulges in carnal pleasures, but later on, alas, come diseases of the body. Even though in the world the ultimate end is death, Maranam, even then one does not relinquish his sinful behaviors. Magnificent shloka. Sukhata kriyate Rama bhogaha सुखता क्रियते रामा भोगः पश्चाद्धन्त शरीरे रोगः पश्चादन्त शरीरे रोगः शरीरे रोगः यद्यपि लोके मरणं शरणं यद्यपि लोके मरणं शरणं तदपि न मुञ्चति पापाचरणम् तदपि न मुच्यते पापाचरणम् two lines. Sukhata kriyate Rama bhogaha paschadhanta sharire rogaha. सुखता क्रियते रामा भोगः पश्चादन्त शरीरे रोगः यद्यपि लोके मरणं शरणं तदपि न मुञ्चति पापाचरणम् यद्यपि लोके मरणं शरणं तदपि न मुच्यते पापाचरणम् फुल श्लोका सुखत क्रियते रामा भोगः पश्चाद्धन्त शरीरे रोगः यद्यपि लोके मरणं शरणं तदपि न मुञ्चति पापाचरणम् सुखतः क्रियते रामा भोगः पश्चादन्त शरीरे रोगे मरणं शरणं तदपि न मुच्यते पापाचरणम् ट्यून में सीखेंगे सुखत क्रियते रामा भोगः सुखते क्रियते भोगः सुखत क्रियते रामा भोगः सुखतः क्रियते रामा भोगः पश्चाद्धन्त शरीरे रोगः पश्चादन्त शरीरे रोगः पश्चाद्धन्त शरीरे रोगः पश्चादन्त शरीरे रोगः यद्यपि लोके मरणं शरणं तद्यपि लोके मरणं शरणं यद्यपि लोके मरणं शरणं यद्यपि लोके मरणं शरणं तदपि न मुञ्चति पापाचरणम् तदपि पापाचरणम् तदपि न मुञ्चति पापाचरणम् तदपि न मुञ्चति पापाचरणम् दो लाइन सुखत क्रियते रामा भोगः पश्चाद्धन्त शरीरे रोगः सुखतः क्रियते रामभोगः पश्चादन्त शरीरे रोगः सुखत क्रियते रामा भोगः पश्चाद्धन्त शरीरे रोगः सुखतः क्रियते रामभोगः पश्चादन्त शरीरे रोगः यद्यपि लोके मरणं शरणं
तदपि न मुञ्चति पापाचरणम् यद्यपि लोके मरणं शरणं तदपि न मुञ्चति पापाचरणम् यद्यपि लोके मरणं शरणं तदपि न मुञ्चति पापाचरणम् यद्यपि लोके मरणं शरणं तदपि न मुञ्चति पापाचरणम् पूरा श्लोक सुखत क्रियते रामा भोगः पश्चादन्त शरीरे रोगः पूरा श्लोक न यद्यपि लोके मरणं शरणं तदपि न मुञ्चति पापाचरणम् सुखदक्रियते रामोदः पश्चादन्त शरीरे रोगः यद्यपि लोके मरणं शरणं तदपि न मुञ्चति पापाचरणम् One more time. सुखत क्रियते रामा भोगः पश्चादन्त शरीरे रोगः यद्यपि लोके मरणं शरणं तदपि न मुञ्चति पापाशरणम् सुखतक्रियते रामोदः पश्चादन्त शरीरे रोगः यद्यपि लोके मरणं शरणं तदपि न मुञ्चति पापाचरणम् भज गोविन्दं भज गोविन्दं भज गोविन्दं भज गोविन्दं गोविन्दं भज मूढमते गोविन्दं भज मूढमते नेक्स्ट श्लोक जितना होता है उतना करेंगे अर्थम अर्थम अनर्थम अनर्थम भावय नित्यं नित्यं नास्ति नास्ति ततः ततः सुखलेशः सुखलेशः सत्यं सत्यं पुत्रादपि पुत्रादपि धनभाजं धनभाजं भीतिः भीतिः सर्वत्रैष सर्वत्रैष विहिता विहिता रीतिः रीतिः Translation: Remember always that wealth is the source of misfortune. The truth is that one cannot extract even a bit of happiness from it. For the rich, there is fear even from one's own son. This is the established way with wealth everywhere. Another beautiful verse. Artham anartham bhavaya nityam अनर्थं भावय नित्यं नास्ति तत सुख लेश सत्यम नास्ति तत सुखलेश सत्यम् पुत्रादपि धन भाजाम भीतिः पुत्रादपि धनभाजां भीतिः सर्वत्रैषा विहिता रीतिः सर्वत्रैषा विहिता रीतिः दो पार्ट अर्थम अनर्थम भावय नित्यम नास्ति तत सुख लेश सत्यम
अर्थम् अर्थम् अनर्थं भावय नित्यं नास्ति सत्यम्। पुत्रादपि धनभाजां भीतिः सर्वत्रैष विहिता रीतिः। पुत्रादपि धनभाजां भीतिः सर्वत्रैषा विहिता रीतिः। पूरा श्लोक। अर्थम अनर्थम भावय नित्यम नास्ति ततः सुख लेश सत्यम। पुत्रादपि धन भाजां भीतिः सर्वत्रैषा विहिता रीतिः। अर्थम् अनर्थं भावय नित्यं नास्ति पुत्रादपि भाजां भीतिः सर्वत्रैषा विहिता रीतिः। जून में अगला क्लास में सीखेंगे। आज सीखा हुआ दोनों श्लोक का एक बार मेरे से पारायण होगा। 27 and 28। गेयं गीता नाम सहस्रम देयं श्रीपतिरूपमजस्रम नेयं सज्जन संगे चेतम देयं दीनजनाय च वेतम भज गोविंदम गोविंदम भज मूढ़मते सुखत क्रियते रामा भोगः पश्चादन्त शरीरे रोगः यद्यपि लोके मरणं शरणं तदपि न मुञ्चति पापाचरणम् भज गोविंदम भज मूढ़मते। All of you repeat after me. Hare Krishna Hare Krishna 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 Hare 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 Rama Hare Rama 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 Hare Hare Rama Rama Hare Hare